श्री अखिलाण्डेश्वरी पुष्पमाला स्तोत्रम् अथवा श्री अखिलाण्डेश्वरी अक्षरमालिका। अद्वातीतपदे अलङ्कृतशिवे अर्थान्तरर्थे परे अत्यर्थे अमलाशये अतिदये अर्धेन्दुभूषोज्ज्वले अध्यक्षे अमराङ्गणा परिवृते अध्यात्मविद्यामये अव्यक्ते अचलादिराजतनये वन्देऽखिलाण्डेश्वरी। आद्ये आगम सम्प्रदाय निपुणे आचार्यवर्यार्चिते आधारादि सरोजपीठ निलये आलोलनीलालके आताम्रादर चारुमन्दहसिते आपीनवक्षोरुहे आब्रह्माच्युत शङ्करार्चितपदे वन्देऽखिलाण्डेश्वरी। इच्छाज्ञान समस्त शक्ति सहिते इन्दीवरश्यामले इन्द्रोपेन्द्रवरपदे इभवनाधीशे इनाराधिते इज्ये इन्दुनिबाणने इबनुते इष्टार्थसिद्धिप्रदे इन्द्राणी नमिते इबाणनसुते वन्देऽखिलाण्डेश्वरी। ईशे ईश विरिञ्चि शौरिवरदे ईड्यालि ईशात्मिके ईर्ष्यादूषितचित्तदूरचरणे ईशप्रिये ईश्वरी ईडये ईश्वरवामभागनिलये ईङ्कारक्लृप्तोदये ईशित्वादिमहाविभूतिनिलये वन्देऽखिलाण्डेश्वरी। उद्यद्भानुसहस्रकोटिकिरणे उर्वीधरेन्द्रात्मजे उत्फुल्लाम्बुजलोचने उभयकावेर्यन्तरालाश्रये उद्यच्चन्द्रनिबाणने उरुतरे उच्चासने उज्ज्वले उद्दामद्युतिपुञ्जमञ्जुलतरे वन्देऽखिलाण्डेश्वरी। ऊहापोह विवेक बाह्यनिलये ऊनातिरिक्तोज्ज्वले ऊर्जस्वन्मणिमेखला विलसिते ऊरीकृतार्थप्रिये ऊर्ध्वादोद्भवयोगमूलनिलये ऊष्मापहारोज्ज्वले ऊदक्षीरसुधाधृतत्रिभुवने वन्देऽखिलाण्डेश्वरी। ऋग्वेदादिनिषेविते ऋतुनते ऋद्धानुकम्पावहे ऋद्धामोदमुखेप्सिते ऋतुनुते ऋक्षौघसंसेविते ऋक्षाधीशकलान्विते ऋणतमो भास्वत्पदाम्बोरुहे हृद्यापूरितविष्टपत्रयनुते वन्देऽखिलाण्डेश्वरी। रूपारूप सदाशिवान्तरगते रूपे सदा रूपिणी रूपातीत परापरार्थनिलये रूढप्ररूढात्मिके नृणां जन्मजरापहारनिलये नृत्राणकल्पद्रुमे नृणां पापविमोचनाद्यफलदे वन्देऽखिलाण्डेश्वरी। क्लृप्ताशेषजगन्महेशनिलये क्लृप्ताङ्गरागोज्ज्वले क्लृप्ता क्लृप्तविशङ्क्यमाणविलसन् मध्यावलीरञ्जिते लिङ्गाराधन तत्परे लिकुचराजत्पाणिपङ्केरुहे क्लृप्ता कल्पमनोहराङ्गलतिके वन्देऽखिलाण्डेश्वरी। लूताधीश गजेन्द्रपूजितपदे लूणाहितेशान्विते क्लीङ्काराङ्कितबिन्दुपीठनिलये क्लीङ्काररूपेडिते लूतातन्तुजडीकृतेशनिलये लूणाहिवल्लीदले लूताक्ष्मापतिमुक्तिदातृमहिले वन्देऽखिलाण्डेश्वरी। एके एकमहाम्बुराशिनिलये एकान्तक्लृप्तोदये एकानेकतया विभक्तभुवने एकातपत्रोज्ज्वले। येनी चारुविलोललोचनयुगे एकावली भूषणे एतत्तत्त्वमयाणिमादिवरदे वन्दे किलाण्डेश्वरी। ऐङ्कारासनमध्यपीठनिलये ऐन्द्रादिलोकप्रदे ऐरावत्युपमानदेहलतिके ऐन्द्रादिशक्तीडिते ऐङ्काराक्षरवेदवेद्यविभवे ऐश्वर्यदानेक्षणे ऐमैमित्यनुसन्धदानभुवने वन्दे किलाण्डेश्वरी। ओमित्येकपदावलीडितपदे ओजो विशेषान्विते ओष्टादावितबिम्बविद्रुमलते ओगत्रयाराधिते ओगैरप्सरसां सदा परिवृते ओताखिलार्तादिपे ओजो राजितवाग्विभूतिविनुते वन्दे किलाण्डेश्वरी। औषीरादिसुगन्धिशोभनकचे औत्पत्तिजालप्रिये औदासीन्यविभिन्नदैत्यविभवे औपाधिकोपान्विते औदार्याकरपादपङ्कजयुगे औपम्यहीनानने औमाकान्तपदप्रदार्तिहपदे वन्दे किलाण्डेश्वरी। अम्बोजासनमुख्यसेवितपदे अम्बोदरश्यामले अङ्गाकल्पितरत्नभूषणशते अण्डौघसंसेविते अम्बाकाशतया विभक्तभुवने अम्बोरुहाङ्घ्रिद्वये अह्नायान्तकसूदनप्रियतमे वन्दे किलाण्डेश्वरी। अस्तागे अवनम्रदेवनिवहे अस्तोकभाग्योदये अर्धाधिक्यमनोहरे अचलजे अष्टाक्षरैरर्चिते अर्घातीतमनोज्ञभूषणशते अक्षीणसौभाग्यदे अर्काम्बोरुहवैरिवह्निनयने वन्दे किलाण्डेश्वरी। कावेरी पुलिनालये कमलजे कामारिवामालये कारुण्यामृतलोचने कविनुते कन्दर्पकान्तिप्रदे कल्याणिक्षितिलोककल्पलतिके कारुण्यवारान्निधे कालाम्बोदरकम्रकुण्डलधरे वन्दे किलाण्डेश्वरी। कर्वाटे खगकेतनानुजवरे खट्वाङ्गपाणिस्तुते कर्वाकर्वविवर्जिते खगमयूकारादिते खड्गिनी खद्योतेशवरप्रदे खगनुते खद्योतकोटिप्रभे खण्डेन्दुज्वलशेखरे खगचरे वन्दे किलाण्डेश्वरी। गङ्गावर्तसमाननाभिकुहरे गण्डोज्ज्वलत्कुण्डले गन्धर्वासुरसिद्धकिन्नरणुते गन्धोत्तमालेपिते गम्भीरामृतसिन्धुमध्यनिलये गाम्भीर्यधैर्यादिके गङ्गोत्तुङ्गतरङ्गशेखरयुते वन्दे किलाण्डेश्वरी। गीतानन्दमये गिरीशनमिते गीतप्रियाराधिते गीतोल्लासिनि गीयमानचरिते गीर्नाथसंसेविते गीष्पद्मावरदे गिरीन्द्रनिलये गीर्वाणवृन्दाञ्चिते गीते गीतमनोहरे गिरिसुते वन्दे किलाण्डेश्वरी। गुप्ते गुप्ततरे गुहेश वरदे गुच्छोज्ज्वलन्मल्लिके गुह्याचारगते गुरुस्तनभरे गुच्छार्धहारोज्ज्वले गुल्पस्ते गुणमन्दिरे गुरुवरे गुल्पोल्लसन्नूपुरे गूढार्तान्तगते गुरुत्तमनुते वन्दे किलाण्डेश्वरी। घण्टाघोरनिनादगातितमः दैत्ये गणश्यामले घर्माघर्ममयूखवह्निनयने घर्मप्रशान्तिप्रदे घोराघोरविघोषदानवगणप्रोद्घुष्टघोरारवे घोरागौगनिवारणे गणनिभे वन्देऽखिलाण्डेश्वरी चातुर्वर्ग्यफलप्रदे सुचरिते चामुण्डिरूपोत्तरे चक्राधिष्ठितपादपद्मचतुरे चन्द्रानने चण्डिके चन्द्रोपेन्द्रचराचरात्मकजगद्रूपे चलत्कुण्डले चञ्चल्लोचनवञ्चितेश्वर शिवे वन्देऽखिलाण्डेश्वरी छिद्रग्नस्मितचन्द्रिकाधवलिते छायेश्वरद्योतिते छन्दान्दोलितभूषणाङ्कितगले छन्दश्रियालङ्कृते छायाधीशधनञ्जयेन्दुनयने छन्नान्धकारारुणे छन्दो वृन्दमहःसुकान्तिनिलये वन्देऽखिलाण्डेश्वरी जम्बोमूलनिधे जनार्दननुते जम्बारि सम्भाविते जम्बूद्वीपमनोज्ञकल्पलतिके जह्न्वात्मजाशेखरे जन्मव्याधिजरापहे जलमये जाम्बूनदालङ्कृते जम्बूनाथ मनोहरे जननुते वन्देऽखिलाण्डेश्वरी झञ्झावाततरङ्गितप्रविमल श्रीनिर्जराप्लाविते झङ्कारीकृतषट्पदालकबरे जाटित्यबुद्धिप्रदे जर्जारारवभूषणे जलजलन् मञ्जीरपादाम्बुजे जल्लीमद्दलजर्जरस्वननुते वन्देऽखिलाण्डेश्वरी ज्ञानानन्दमहासमुद्रतरणे ज्ञानात्मरूपा परे ज्ञानज्ञेयमये त्वदङ्घ्रिभजतां ज्ञानप्रदे ज्ञानिनां ज्ञानाज्ञानमयस्वरूपिणि शिवज्ञानप्रकाशप्रदे ज्ञातिक्षेत्रकळत्रधान्यधनदे वन्देऽखिलाण्डेश्वरी टक्काद्यायुधभूषणोज्ज्वलकरी ठावेक्ष्यमाणानने डिम्बाहुङ्कृतडङ्कृतासुरशरे डोलाडिदेशस्मिते डिम्बाकारतया सुपालितजने डक्कारवोद्घोषिते दण्डण्डेति जटिक्वणादिमहिते वन्देऽखिलाण्डेश्वरी तत्त्वार्थप्रतिपाद्यमानचरणे तत्त्वत्रयोद्दीपिके तत्त्वातीतपदे तपोधननुते तारेशचूडामणे तारुण्यामृतसिन्धुमध्यलतिके ताक्ष्यध्वजारादिते तापिच्छस्तबकद्युते तनुलते वन्देऽखिलाण्डेश्वरी स्थाणुप्रेमनिधे स्थितीशमहिते स्थैर्यस्थिते स्थापिके स्थानास्थानकृतार्थदेहि निवह स्थित्यन्तसर्गोद्यते स्थानाधिक्यमनोहरे स्थिरतर स्थान्वन्तरालाश्रये स्थूलागोचरदर्शने स्थितिमये वन्देऽखिलाण्डेश्वरी दाक्षाचारवरप्रदे दमयुते दक्षे दयाङ्कूरिते दान्ते दृष्टुमनोहरद्विजवरे दन्तावलारादिते दानादानविदानचोदनपरे दातृस्वरूपापरे दैन्याध्यात्मिकतापहारि चरणे वन्देऽखिलाण्डेश्वरी दिव्यज्ञानमये दिवाकरनिभे दिव्याम्बरालङ्कृते दिव्यस्त्रीजनसेविते द्विजमये दीक्षाप्रदानोद्यते। दीप्ते दीप्तशशाङ्कवह्निनयने दीनादिमुक्तिप्रदे। दिक्पालादिदिगम्बरार्चितपदे वन्देऽखिलाण्डेश्वरी। दुर्भिक्षादिसमस्तदुःखहरणे दुःशीलतापापहे। दुर्गाद्यावृतिदेवतार्चितपदे दूर्वाङ्कुरश्यामळे। दुर्लक्ष्यागमचित्तदूरचरिते दुर्गादिवस्यापरे। दुर्वासादिमुनीश्वरस्तुतिपदे वन्देऽखिलाण्डेश्वरी। धर्मिष्ठे धरणीधरेन्द्रतनये दारादरोद्यत्प्रभे। धम्मिल्लाञ्छितमल्लिकादिकुसुमे धर्मादिसंसेविते। धर्माद्यर्थचतुष्टयस्थितिपदे धामत्रयाराधिते। धन्ये धार्मिकचित्तनित्यनिलये वन्देऽखिलाण्डेश्वरी। नानारत्नविभूषणे नवगणश्यामे नटेशप्रिये। नक्षत्रेशधरे नगेन्द्रनिलये नागारिवाहानुजे। नानादेववृते नरोत्तमनुते नाथे नृमुक्तिप्रदे। नाकौको गणनम्यमाणचरणे वन्देऽखिलाण्डेश्वरी। नीहाराचलकन्यके निगमगे नित्यात्मिके निर्मले। निःशेषाण्डसुमातृके निशिचराराध्ये निशीशाङ्किते। नीपारण्यनिवासनित्यरसिके निर्निद्रपद्मेक्षणे। निःशोकाकृतिके निरञ्जनपदे वन्देऽखिलाण्डेश्वरी। पद्मे पद्मनिबाणने परतरे पद्मार्चिताङ्घ्रिद्वये। पद्मस्ते परदानवारि विनुते पद्मासनाराधिते। पद्मास्ये परलोकसाधनपरे पञ्चाक्षरालङ्कृते। पक्षापक्षविवर्जिते परशिवे वन्देऽखिलाण्डेश्वरी। पुल्लाम्बोजदलेक्षणेन्दुविकृतालिकाभिरामानने। पूत्काराहिपणाधरेन्द्ररमणी नृत्तान्तरालस्थिते। स्फायत्पण्डितसूक्तिमर्मविभवे स्फाटिक्यतेजोमय। स्फूर्जत्कान्तिमये फणीन्द्रवरदे वन्देऽखिलाण्डेश्वरी। बाले बालपराक्रमे बहुविधे बालप्रवालाधरे। बालादित्यसमप्रभे बहुनुते बालेन्दुभूषोज्ज्वले। बन्धुकारुणविग्रहे बहुविध ब्रह्माण्ड भाण्डोदरी। ब्रह्मागस्त्यसुरेन्द्रवन्दितपदे वन्देऽखिलाण्डेश्वरी। भावातीतपदप्रवर्तितगुणे भाषे भवाराधिते। भावाद्ये भवरोगभञ्जनकरे भद्रे भयच्छेदिनी। भव्ये भाग्यवदुत्तमेढ्यचरणे भागीरथीशान्विते। भास्वच्चन्द्रविलोचनार्चितपदे वन्देऽखिलाण्डेश्वरी। माये मन्मथसेविते मरकतश्यामे मनोज्ञामले। मायामोहविवर्जिते मणिमया कल्पे महामञ्जुळे। मायातीतमहामुनीन्द्रवरदे माणिक्यकेयूरके। मालालङ्करणे मतङ्गतनये वन्देऽखिलाण्डेश्वरी। मित्राग्नीन्दुविलोचने मिहिरभे मीनोल्लसल्लोचने। मिथ्याज्ञानमनोतिदूरचरणे मीनध्वजाराधिते। मीमांसादिसमस्तशास्त्रमहिते मृष्टान्नदानोद्यमे। मित्रोद्भासिनि मित्रवह्निविनुते वन्देऽखिलाण्डेश्वरी। मुग्धे मुग्धशशाङ्कशेखरयुते मूलागमार्थोदये। मुक्ते मूषिकवाहनार्चितपदे मूर्तित्रयाराधिते। मालादारगते मुखाब्जविलसन् मुग्धस्मिते मुक्तिदे मुद्रामोदितमानसे मुनिनुते वन्देऽखिलाण्डेश्वरी। यज्ञे यज्ञफलप्रदेयमनुते यक्षेश्वराराधिते यक्ष्मग्ने यमसूदनप्रियतमे यज्ञेश सम्पूजिते। यन्त्रस्ते यतिपूजिते यतिकृतश्रीचक्रभूषोज्ज्वले यक्षिण्यादिसमस्तशक्तिविनुते वन्देऽखिलाण्डेश्वरी। रामे रामवरप्रदे रसकले राजीवपत्रार्चिते राकाचन्द्रनिभे रमार्चितपदे राजाधिराजानते। रम्ये राजतशैलशृङ्गनिलये रत्याप्तपत्यानुते रागद्वेषविहीनचित्तसुलभे वन्देऽखिलाण्डेश्वरी। लावण्याम्बुनिधे ललाटनयने लम्बोदराराधिते लाक्षारञ्जितपादपद्मयुगले लम्बालकोद्भासिते। लङ्केशारिनुते लयोद्भवकरे लक्ष्मीपतिड्यप्रिये लक्ष्यालक्ष्यमनोज्ञमध्यलतिके वन्देऽखिलाण्डेश्वरी। वाच्ये वारिजलोचनार्चितपदे वाग्देवताराधिते वामाद्ये वरशैलराजतनये वामादिशक्त्यात्मिके। वश्याकर्षणसिद्धिमूलगुलिके वादित्रनादप्रिये वाणी वल्लभवज्रपाणिवरदे वन्देऽखिलाण्डेश्वरी। शान्ते शङ्करवल्लभे शशियुते शातोदरिश्यामले शङ्काहीनविशोकदे शतमखाराध्ये शशाङ्कानने। शक्ते शक्तिधरार्चिते शमदनाधीशार्चिते शारदे शैवाद्यागमपारगे शमदने वन्देऽखिलाण्डेश्वरी। षट्चक्रान्तगते षडक्षरमये षट्त्रिंशत्तत्त्वात्मिके षट्पद्मान्तपुरे षडानननुते षट्कोणसम्भाविते षट्वक्त्रद्विपवक्त्ररामवरदे षड्ग्रन्थिवन्द्यात्मिके षट्शक्तिप्रभवात्मनप्रियतमे वन्देऽखिलाण्डेश्वरी। सर्वाभीष्टफलप्रदे सुमतिभिः संसेविते सात्विकैः सर्वालङ्करणे सदाशिवमये सम्पत्करे साक्षिणी। साधिस्ते सरसीरुहाक्षियुगले सङ्घट्टवक्षोरुके साक्षात्कारिणि सर्वलोकवरदे वन्देऽखिलाण्डेश्वरी। हाहाकाररवैस्त्रिभिस्तुतपदे हाराभिरामे समे हंसोल्लासितरम्यविश्वविभवे हम्बीजमूलाङ्कुरे। हस्ते हस्तिवनालये हरिहर ब्रह्मेन्द्रवन्द्येश्वरी हंसातीतपदे हकारचरिते वन्देऽखिलाण्डेश्वरी। लम्बीजे लकुले लतामृदुतनो लङ्कारसम्पूजिते लम्बीजेन सुलक्षितेऽड्यविभवे क्लीङ्काररूपान्विते। ळान्ते हन्तगरे जवात्समुदिते त्रस्तान् सुरान् वीक्ष्य तद् ळान्ते के विनियच्छदीशमखिले वन्देऽखिलाण्डेश्वरी। क्षोणीशाग्र्यपदैकलक्षणविधिक्षेपप्रमाणे क्षणे क्षिप्रा दक्षिणकुक्षिशिक्षणमनःक्षेत्रज्ञसंरक्षिणी। त्र्यक्षालक्ष्यतितिक्षु दक्षदमनक्षान्तान्तसंवीक्षणे क्षन्तव्यं क्षितिभृत्सुते स्तुतिवचक्षुद्रं मदीयं शिवे। इति गिरिवरपुत्री पादराजीवभूषा भुवनममलयन्ती सूक्तिसौरभ्यसारैः। शिवपदमकरन्दस्यन्दिनी मण्डिदाना मदयतु कविभृङ्गान् मातृका पुष्पम्। इति श्री अखिलाण्डेश्वरी पुष्पमाला स्तोत्रं सम्पूर्णम्। श्रीगुरुभ्यो नमः।